काळाग्राम कटाक्षरी हरिकुळ भयदा मौळी वर्धेन्दुरेखा शङ्खं चक्रं कृपाणं त्रिशकमपि करे रुद्वहन्ति त्रिनेत्रं सिंहं स्कन्धाधिरूढा त्रिभुवनमखिलां तेजसा पूरयन्ति। जय दुर्गा त्रिदश परिवृतं सेविता सिद्धिकामये, सेविता सिद्धिकामये। या चण्डी मधुकैटभादिदैत्यदलिनी, या माहेशमूलिनी, या धूम्राक्षिचण्डमुण्डमथिनी, या रक्तबीजासिनी, शक्ति शुम्भ निशुम्भ दैत्यदलिनी, या सिद्धि लक्ष्मीपरा, सा देवी नवकोटि मूर्ति सहिता मां पादे विश्वेश्वरी, मां पादे विश्वेश्वरी। ॐ विद्युद्वामं समप्रभा मृगपदे स्कन्धं भीषणः कन्याभिकरालखेटविलसा हस्ताविरा सेविता, हस्ताविरा सेविता। मन्त्रहीनं क्रियाहीनं भक्तेन सुरेश्वरी, यत्पूजितमया देव परिपूर्णो तदस्तु मे, परिपूर्णो तदस्तु मे। आवाहनं न जानामि, न जानामि तवार्चनम्, पूजां चैव न जानामि क्षमतां परमेश्वरी। भीमस्यापि रणे भङ्गो मुनिरपि मतिभ्रमः, यदशुद्धमशुद्धं वा मम दोष न विद्यते। ॐ शान्तिः, ॐ शान्तिः, ॐ शान्तिः, ॐ तत्सत्।